ओम नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीये चतुर्दं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनैयया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम्। ब्रह्मचर्य दृढताभिर्यमैः प्राप्लवादिनियमैश्च पाविताः कुर्महे दृढममे सुखासनम् पङ्कजाद्यमपि वा भवत्वराः तारमन्तरमनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथा प्रहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषुते प्रयत्नतः धारये मदिषणां मुहुर्मुहुः तेन भक्तिरसमन्तराधृताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयिते बभासते तत्समास्वदनरूपिणीं स्थितिम् त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युत आरभे महि च धारणाधिकम् इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्र सुषुम्नयासनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्सरः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवस्त्रदहनोष्मणार्थ्ययेत्ते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सौविभृद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति अथ
चतुर्थं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राकृतपक्षये। मायायार्गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम्। नो मृत्युश्च तदामृतं च समभून्नाह्नो न रात्रे स्थितिः। तत्रैकस्त्यमशिष्यथा किल परानन्दप्रकाशात्मना। कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यौ विभो। चिल्लीरारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषान्नैव वदन्त्यसत्त्वमयि भो शक्तात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः। एवं च द्विपरार्धकालविगतौ वीक्षांसि सृक्षात्मिकाम्। बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं। मायातः खलु कालशक्तिरखिला दृष्टन् स्वभावोऽपि च। प्रादुर्भूय गुणान् विकास्य विदधुस्तास्याः सहायक्रियाम्। मायासन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान्। भेदैस्तां प्रतिबिम्बतो विविशवान् जीवोऽपि नैवापरः। कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयम्। माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते। तत्रासौ त्रिगुणात्मकोऽपि च महन् सत्त्वप्रधानस्वयम्। जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वन्महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात्। सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाझ वैकारिकः। भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना। देवानिन्द्रियमानिनो कृत दिशावातार्कपाशस्विनः। वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्र शारीरकान्। भूमन्मानसबुद्ध्यहङ्कृति मिलच्चित्ताख्यवृत्यन्वितम्। तच्छान्तःकरणौ विभो तव बलात् सत्त्वांस एवास्पृजत्। जातास्तैजसतो दशेन्द्रियगणः सत्तामसां शान्तः पुनः। तन्मात्रं नभसो मरुत्परुपते शब्दो जनित्वबलात्। शब्दाद्यो मततः ससज्जित विभो स्पर्शन् ततो मारुतम्। तस्माद्रूपमतो महोदचरसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्।
एते भूतगणास्तथेन्द्रियगणा देवास्य जातः पृथक् नोषेकुर्भुवनाण्डनिर्मितविदौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमोऽन्या विशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैर्यन्यमण्डौ व्यधाः अण्डं तत्खलु पूर्वस्पष्टसलिले तिष्ठत् सहस्रं समाह निर्बिन्दन्न कृथा चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्ति नाम पञ्चमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयन् खलु महान्मद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवा महास्तव मुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य नित्सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यनैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दापि केशवघनास्तव केशपाशाः उल्लासिचिल्लियुगलं द्रुहिणश्च गेहां पक्ष्माणि त्रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणाश्च दशनाशमनश्च दंस्व मायाविलासहसितं स्वसितं समीरः जिह्वाजलं वचनमीश संकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनःसुधांसुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिप्समुद्रनिवहावसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्टसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमजीयादिधौ वपुरन् निर्वचनीयमीश
ईदृग्जगन्मयवपुस्तव कर्मभाजाम् कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट् देहस्य जगदात्मत्ववर्णनं नाम नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठवर्णनं वैकुण्ठदर्शनं च एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्पीतरजो विकारविकसन्नानासि तृक्षारसः तोयो विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तत्थिवान् तावत्यं जगतां पदेतपतपेत्येवं हि वैहायसीं वाणीमे नमश्रुतिसुखा कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलपूर्णे जगन्मण्डले दिक्षोद्वीक्ष किमप्यनेक्षितमता वाक्यार्थमुत्पश्यत दिव्यो वर्षसहस्रसमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावधातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम सर्वशमलौ वैकुण्ठ रूपं जयेत् नानादिव्यवधूजनैरभिवृत विद्युल्लतातुल्यया विस्फोन्मादनहृद्यगात्रलतया विद्योतिता शान्तर त्वत्पादाम्बुजशौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदी प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणम् विश्वेशान्तवरूपमैक्षत विधिस्तत्रे विभो भातु मे कालाम्भोदकलाय कोमलरुचिं चक्रेण चक्रन् दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगधारि पङ्कज धर श्रीमद्भुजामण्डलम्
स्रष्टुस्तुष्टिकरो वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवसौ वधो निपतितः प्रीत्या कृतार्थीभवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तं त्वां भजे आताम्रे चरणे विनम्रमधतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्त गूढस्वयम् सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्ति वैकुण्ठदर्शनं चेत्ति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।